अश्विनौ व्यात्तौ। इष्टम् मरिषाणा अमुम् मरिषाणा सर्वम् मरिषाणा सहस्रशीर्षम् देवम् विश्वाक्षम् विश्वशम्भुवा विश्वम् नारायणम् देवमक्षरम् परमम् पदम् विश्वतः परमान्नित्यम् विश्वम् नारायणगम् हरे विश्वमेवेदम् पुरुषस्तद्विश्वमुपजीवति पतिम् विश्वस्यात्मेश्वरगुम् शाश्वतगुम् शिवमच्युत नारायणम् महाज्ञेयम् विश्वात्मानम् परायण नारायणपरो ज्योतिरात्मा नारायणः परः नारायणपरम् ब्रह्मतत्त्वम् नारायणः परः नारायणपरो ध्याता ध्यानम् नारायणः परः यश्च किञ्चिद्यः सर्वम् दृश्यते श्रूयते वा अन्तर्बहिश्च तत्सर्वम् व्याप्य नारायणस्थितः अनन्तमव्ययम् कविकम् समुद्रेन्दम् विश्वसम्भव।